ओम श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः। सांख्ययोग। संजय उवाच। तं तथा कृपयाविष्टमश्रुपुन्नाकुलक्षणं भीषिमन्तमिदं वाक्यम् अवाच मधुसूदनः। श्रीभगवानुवाच। कृतस्वकस्मणमिदं विषमे समुपस्थितम् अनर्जुष्टमसर्गमकीर्तिकरमर्जुनः। अल्कैवमस्माकमः पार्थो नेततजोपपद्यते। क्षुद्रं हृदय दैवल्य तक्ततिष्ठ परन्तपः। अर्जुन उवाच। कथं भीष्मो महदसंख्यो द्रोणं च मधुसूदनः। इषुभिः प्रतिजोष्यामि पूजरा वरिसूदनः। गुरुन्न हत्वानि महाभूभवन् श्रेयभक्तो भकहीपलोके। हत्वार्थकामंस्तु गुरुन्निहैव भुञ्ज्य भोगानुरुधिरपदिग्धान्। न चेत् विद्मः कर्तन्नगर्यो जद्वा यदि माम जयेयुः। जानेव हत्वा न यदि विश्यामः स्तेव स्थितः प्रमुखे धातराष्ट्राः। कार्पण्यदोषपहत स्वभावः पृच्छामि तं सम्भ्रमूढचित्ताः। जश्रयस्तनिशितं ब्रूहे स्तनशिष्येऽस्ति साधिमं त्वं प्रपन्नम्। न हि प्रापस्यामि ममापनुदद्दुच्छगमुचषणमिन्द्रियाणि। अवापभूमपत्पन्नमृदं राजसुराणामपि चाधिमं पत्यम्। संजय उवाच। एवमुक्ता ऋषिकेश गूढकेशः परन्तप। नोजश्च इति गोविन्दं तूष्णीं बभूवः। तमुवाच ऋषिकेश प्रवसन्निव भारतः। सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच। अशोच्यानन्न शौचसं प्रज्ञावादंश्च भाषसे। गता शून्यं गता शुचं नानुशोच्यन्ति पण्डिताः। न ते बाहं जातो नाशं न ते नेमे जनाधिपाः। न चैवन्न भविष्यामः सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा। तथा देहान्तरप्राप्तिर्धीरशस्त्रं न मुह्यति। मात्राश्च वर्षेस्तु कौन्तेयः शीतोष्ण सुखदुःखदाताः। अगमापायननित्यं शितिक्षस्व भारतः। जङ्घि न व्यथयन्त ते पुरुषं पुरुषसर्वः। समादुःखं सुखं धीर समृद्धत्वाय कल्पते। नाशोतो विद्यते भावो विद्यते सतः। उभयोरपि दृष्टन्त नयदर्शत्तदर्शिभिः। अविनाशी तद्विधि येन सर्वमिदं ततम्। विनाशमवयस्यस्य न कश्चित् कर्तुमर्हसि। अन्तवन्त इमे देहा नित्यशक्ता शरीरिणः। अनाशी न प्रमेयश्च तस्माद्युद्धस्व भारतः। जङ्गेन व्यन्ति हन्तारं दश्चेनं मन्यते हतम्। उभौ तेन विजानीतं नान्तं हन्ति न हन्यते। न जायते म्रियते वा कदाचिन्नायं भूतं भवितं न भूयः। अजोऽपि नित्यशाश्वतं पुराणो न हन्यते हन्यमाने शरीरे। वेदविनाशिनो नित्यं ज एनामजव्ययम्। कथं स पुरुषं व्याघ्रो सङ्घयन्ति हन्तिकम्। वासांसि जीर्णानि तथा विहाय नवानि गृह्णाति नरोपराणि। तथा शरीराणि विहाय जीर्णान्यन्यानि सञ्जाति नवानि देहि। नैनं छिदन्ति शस्त्राणि नैनं दहति पावकः। न चैनं क्लेदयन्त्यापो न शोषयति मारुतः। अच्छेद्यायमदाय मक्लेदशस्येव च। नित्यसर्वगतः स्थाणुरचलयं सनातनः। अव्यक्तयमचिन्तयमविकार्यमुच्यते।
तस्मद्वेदं विदितेनं नानुशोचितुमर्हसि अध नैतं नित्यजातं नित्यवामनसेमृतं तथापि तं बहुमतं नैव शोचितुमर्हसि जातस्य हिं ध्रुवं मृत्युं ध्रुवं जन्मामृतस्य च तस्मादपरिहार्यर्थे न च शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तानि धनान्यव तत्र का परिदेवना आश्चर्यवत् पश्यन्ति कश्चिदेनमाश्चर्यवद् वदति तथैव चानः आश्चर्य वचेनं मनतः शृणोति श्रुतापौनं देवन्न कश्चित् देहि नित्यमवधेहं देहं सर्वस्य भारतः तस्मात् सर्वाणि भूतानि कुटश्च शोचितुमर्हसि स्वधर्मापि च वेखेहं न विकम्पितुमर्हसि धर्माधियुद्धश्रेयेण क्षत्रियस्य न विद्यते जदृच्छया च पपन्नं स्वर्गद्वारमपावृतम् सुखिनः प्रक्षत्रियः पार्थ लोभन्ते जुतमीदृशम् अथ चेतमिमं धर्म संग्रामं न करिष्यसि ततः स्वधर्मकृतिर्च हित्वा पापमवाप्स्यसि अकीर्ति चापि भूतानि कथयिष्यन्ति ते वयाम् सम्भवितश्च चाकीर्तिर्मरणादतिरिच्यते भयाद्रूणाद् परतं मत्स्यन्ते त्वं महारथाः जेषमत बहुमत भूतजास्य शिलाघवम् अवाच वादंश्च बहुन्तपदिशन्ति तवाहिताः निन्दंश्च साततः तकं दुःखं तरं नु किम् हत वापापसासि स्वर्गं जित्तभाख्यमसम्यहम् तस्मादुष्ठिश्च कौन्तेय युद्धाय कृतनिश्चयाः समदुःखे समे कृत्वा लाभलाभौ जयाजयोः ततः युद्धस्य नैव पापमवाप्स्यसि तेषा ते विहिता साङ्ख्यो बुद्धियोगामृतं शृणुः बुद्ध्ययुक्तजया पार्थ कर्मबन्धप्रहास्यसि नेह विक्रमणः षष्ठी प्रत्यवाय न विद्यते स्वल्पमप्यस धर्मस्य त्रायतो महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दनः बहुशाखाह्यनन्तश्च बुद्धयो व्यवसायिनाम् जामीमां पुष्टितां वाचं प्रवदन्ति विपस्थिताः वेदवादहर्तावार्थोऽन्यदस्तीति वादिनाः कामात्मानः सर्गपरा जन्मकर्म फलप्रदाम् क्रियाविशेषबहुलां भोर्गशौचगतिं प्रति भोर्गशौचप्रसादकानां तया प्रहृतचेतसां व्यवसायात्मिका बुद्धिः सोमधून विधीयते त्रिगुणविषया वेदं निश्चयगुण भवार्जुनः निर्द्वन्द्वनित्यशस्त्रस्य निर्जगोक्षेमात्मवान् जावनर्थोदपाने सर्वस्य सम्प्लुतोदके तावन् सर्वेषु देवेषु ब्राह्मणस्य विजानतः कर्मण्यवाधिकारस्ते मा फलेषु कदाचनः मा कर्म फलेषु हेतुर्ब्रह्म ते सङ्घोषकर्मणि योगस्था कुरु कर्माणि सङ्गतक्ता धनञ्जयः सिद्धसिद्धौ समे कृत समतो योगोच्यते दृढेनं ह्यपरं कर्म बुद्धियोगा धनञ्जयः बुद्धशरणमन्ये च कृपणा फलहेतवः बुद्धियुक्ता जहातिह उभे सुकृतदुष्कृतेः तस्माज्योगाय युज्यस्व योगः कर्म सुकौशलम् कर्म जं बुद्धियुक्तां हिं फलं दोक्ता मनीषिणः जन्मबन्ध विनिर्मुक्तं पदगच्छन्तनामयम्
यदा ते महकल्लेणं बुद्धिव्यतिरिष्यति तदा ग्रन्थादिनिर्वेदं स्वतःश्रुतश्च श्रुतिभिः प्रतिपन्ना ते तथा शास्त्रस्ते निश्चलाः समाधावचला बुद्धिः तथा जोगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञः स का भाषा समाधिश्च केशवाः स्थितधिं किं प्रमासेत किमासेत व्रजेत किम्। श्रीभगवानुवाच प्रजहाति तदा कामन् सर्वान् पार्थो मनोगतान् आत्मन्यवात्मना तुष्टं स्थितप्रज्ञः तदुच्यते। दुःखेषोऽनुद्विग्नमना सुखेषु विगतस्पृहाः भीतरागभयो क्रोधः ज सर्वत्र न भीष्णेः ततः प्राप शुभाशुभम् नाभिनन्दन्ति न द्वेष्टिस्तत्प्रज्ञा प्रतिष्ठिताः। यदा संहरते चायं कुर्मगण्डिवं न सर्वशः इन्द्रियाणि पराण्याहुरिन् तस्य प्रज्ञा प्रतिष्ठिताः। विषया विनिवर्तन्ते निराहार्य सदेहिनः रसवर्जरसप्यासं परां तृष्णा निवर्तिताः। जततो ह्यपि कौन्तेय पुरुषस्य विपस्थिताः इन्द्रियाणि प्रमाथीनि हरन्ति प्रभसं मनः तानि सर्वाणि संयम्य युक्तासि ममत्परः वशे हि यस्य ध्येयानि तस्य प्रज्ञा प्रतिष्ठिताः। ध्यायतो विषयात् पुरुषं संखतेषुपजायते संगं संजयते कामः कामात् क्रोधभिजायते क्रोधाद्भवति सम्मोहः सम्मोहात् श्रुतिविभ्रमः श्रुतिब्रह्मात् सद्बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तेषु विषयानिन्द्रियश्चरन् आत्मवशः विधेयात्मा प्रसादो समिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्यासु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न च युक्तस्य भावनाः न च भावयतः शान्तिरस्यन्तः कुतः सुखम् इन्द्रियाणां हि चरान्तं जन्मनोऽनुविधीयते तदा संहरति प्रज्ञा वायुर्नामभिबम्भसि तस्मादस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियर्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिताः। यदासीन सर्वभूतानां तस्य जागर्ति सम्भवीः यस्य जागर्ति भूतानि सानि सा पश्यतो मुनेः अपूर्जङ्माणमचलं प्रतिष्ठं समुद्रमात्मः प्रविशन्ति तद्वत् कामं च प्रविशन्ति सर्वे सशान्तिमात्मोदिनमा कामकामीः विहाय कामं च सर्वान् पुमांसरति निःस्पृहः निर्ममो निहङ्कारः सशान्तिमधिगच्छति एष ब्रह्मेति पथ नैन प्राप्तुं विमुह्यति चित्तसामन्तकाले ब्रह्मनिर्वाणमृच्छति। ॐ तस्सदिति श्रीमद्भगवद्गीता सूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। भीमशापीरणे भङ्गो मुनिरपि मतिभ्रमः यदि शुद्धमशुद्धं